अत्र तु द्वेधा एव रुद्र्यां शिवस्य उभयविधोऽपि रूपः आराध्यः। जाते रुद्रशिवा तनुरघोरा पापकाशिनी अपरः भवति। ये जाते रुद्रशिवा तनु तया नस्तन्वासन्त मया गिरिशन्ता विचाकशी। और अस्य पूर्वम् अस्य मुन्यौ उतो दैहवे नमो बाहुभ्यां ते नमो जाते रुद्रशिवा तनुरघोरा पापकाशिनी। एकः घोरं रूपम् अपरं पापकाशिनी अर्थात अनुग्रह कर्दिरी मूर्तिः रुद्रस्य भवति द्वितीया अनुग्रहाद्या। तो अतएव एकस्मिन्नेव अधिकरणे रुद्रे तत्र माङ्गल्यास्पदत्वं परममाङ्गल्यं भवति किम् परममाङ्गल्यं भवति सर्वानर्थनिवृत्ति परमानन्दरूप मोक्षः तस्य प्रापकत्वम् और तत्र तस्य प्रतीपान् परमानंद प्राप्ति सर्वानर्थ निवृत्ति प्रतीपान् प्रत्यूहान् निस्सारयितुं प्रत्यूहानां निग्रहाय भवति भगवतः रौद्रमूर्ति। जाते रुद्रशिवा तनुर अघोरा पापकाशिनी। घोरा मूर्ति भवति पापकाशिनी पापादि प्रणाशनी और सौम्या मूर्ति घोरा मूर्तिर्भवति पापादि प्रत्यूहानां निस्सारणाय यद् भगवतः रौद्रं रूपम् आसाद्यते तद्भवति। अतएव रुद्रे एकस्मिन्नेव अधिकरणे सम्पूर्णं सुसंगतं भवति। स्वरूपलक्षणतया निर्णीतं सर्वज्ञत्वनित्यतृप्तम् अनर्थम् एव स्यात्। तो अत्र सर्वसंहर्तृत्वे ब्रह्मणः सर्वसंहर्तृत्वे सति किं भवति अज्ञान तमो मोह क्रोधादिक अमंगल गुण सांकर्य प्रसंग स्यात्। स्वरूपलक्षणा अत्र किं भवति शैवागमिकानां मते अत्र वेदादिषु इव उपनिषत्सु सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि अत्र स्वरूपलक्षणा न भवति परञ्च स्वरूपलक्षणा भवति सर्वज्ञत्व नित्यतृप्ति अनादिप्रबोधत्वं नित्यमूलुप दृक्शक्ति धामता ऐश्वर्यं नित्यमूलुप दृक्शक्ति धामता। तो एतेषां सांकर्यम् एषामानर्थक्यं स्यात्। तस्मात् ब्रह्मणो अन्य एतादृशगुणाः संहरता भवति इति पूर्वः पक्षः। तो ब्रह्मणः यत् मन्यु इत्यादि लक्षितः मन्यु इत्यादिभिः उपलक्षितः लक्षितः ब्रह्मा एव भवति। तत्र ब्रह्म व्यतिरिक्तः कश्चित् अन्यः जीवविशिष्टः भवितव्यः। एकः पक्षः। सिद्धान्तस्तु ब्रह्मैव सर्वसंहर्तृत्वेन श्रूयते कुतः चराचरग्रहणात्। तो ब्रह्मणः एव सर्वसंहारकत्वम् अत्र सिद्ध्यति न तु कश्चित् देवताविशेषस्य रुद्रस्य। तदुक्तं निखिल चराचर प्रपंच भोक्तृत्वम् अयुक्तम् इति तदैव ब्रह्मत्वे लक्षणम्। चराचर प्रपंच भोक्तृत्वम् अयुक्तं तत्र भक्षणं संहारकर्तृत्वं तत्सर्वं तमप्रधानत्वात् एव संभवति। तमः प्रधानस्य ब्रह्मणः एव तमप्रधान तत्र तस्य कृते प्राणिहिंसनादि व्यापारस्य परममाङ्गल्यादि माङ्गल्यास्पदत्वादि व्यापारेभ्यः गुणेभ्यः विरोधः समायाति। अत एव तस्मात् ब्रह्मणो अन्य एतादृशगुणः संहरता भवति। सिद्धान्तस्तु ब्रह्मैव सर्वसंहतत्वेन श्रूयते कुतः चराचरग्रहणात्। तत्र सिद्धान्तः यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनम् इति काठकश्रुतिः ब्रह्मणः एव तत्र सर्वकर्तृत्वं। किन्तु अत्र यदास्मदादीनां भाष्ये लिखितं विशिष्टस्य ब्रह्मणः विशिष्टस्य प्रपञ्चस्य उत्पत्त्यादि तत्र उत्पत्ति स्थित्यादि हेतुत्वं भवति। एवमेव विशिष्टस्य एव तदत्र भवति तमः विशिष्टस्य ब्रह्मणः एव संहारकर्तृत्वं सिद्धान्तितं। यदुक्तं निखिलचराचर प्रपञ्च भोक्तृत्वम् अयुक्तम् इति तदैव ब्रह्मणः लक्षणम्।
निखिल चराचर प्रपंच भूतृत्वम ब्रह्मणः अयुक्तम तन्न सिद्ध्यति तद अलक्षणं तो तदैव ब्रह्मत्वे लक्षणं ब्रह्मत्वं नाम निखिल चराचर प्रपंचस्य शेषित्वं प्रलय शेषित्वमेव ब्रह्मण ब्रह्मत्वे लक्षणं परिचिन्न शक्तिर्जीवस्य अत्र ब्रह्मत्वे लक्षणम् इति उक्ते अत्र तटस्थलक्षणया इव ब्रह्मणः ये एवं विधः निरूपणं शक्यते परिचिन्न शक्तिर्जीवस्य सकलचराचर संहरण सामर्थ्याभावात् ब्रह्म व्यतिरिक्तस्य कस्यचित् जीवविशेषस्य जगज्जन्मादि हेतुत्वम् उत्पत्तिस्थितिलय संहारादिकत्वं भवति तेन तस्य संहारादो यत् क्रौर्यम् और प्राणिविच्छेद इत्यादि व्यापारः यत् प्रोक्तम् इति चेत् तस्य तन्निराकृतं तस्य उपसंहरते महाग्रासाय वै नमः। अग्रे भवता पठ्यते तस्मा उपसंहरते महाग्रासाय वै नमः। ये महाग्रास एव अथर्वशिरसि यः परमेश्वरस्य महाग्रास इति नाम वर्तते स एव महाग्रास नामकः भगवान् परमेश्वरः आगमेषु अलङ्ग्रास हठपाक इति नाम्ना विधीयते। उपसंहारः महाग्रासः उपसंहार यथा भोजनादि व्यापारे कवलं निगीयते आत्मसात् क्रियते एवमेव परमेश्वरः स्वस्मिन् प्रविलापयति प्रविलापनतस्तानि बीजावस्थापन प्रविलापनतस्तानि बीजावस्थापनं भवति यदि भूयः उन्मीलनाय यत् सृष्टेः षट्त्रिंशत्तत्त्वात्मकस्य प्रपञ्चस्य बीजतया अवस्थितिर्कारणावस्थायां भवति तद्भवति बीजावस्थापनं प्रविलापनं स्वस्मिन् महाग्रासः अर्थात् स्वात्मसात् यदानीं भवति ततः ऊर्ध्वं सृष्टिर्न भवति। य इमा विश्वा भुवनानि जुह्वत् इति ब्रह्मणो निजप्रकाशबह्नौ निखिल भुवन हव्य हौतृत्वम् अवगम्यते। य इमा विश्वा भुवनानि जुह्वत् अव्यक्तोपनिषद रीत्या इदानीं हिरण्यगर्भ ब्रह्मा विष्णोः सकाशात् उत्पन्नः तदानीं स तु सृष्टिकर्मणि भगवता नियुज्यते। सृष्टिकर्म कथं स्यात् तत्र यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि भगवान्यासन् इत्यस्य व्याख्यानं वर्तते। प्रथमं यज्ञं यद्भवति यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि भगवान्यासन् तत्र उक्तं ब्रह्मन् तवेन्द्रियाणि याजकानि ध्यात्वा सकलं प्रपञ्चं हविः रूपेण ध्यात्वा चिदग्नौ ज्ञानाग्नौ तत्सर्वं जुह्यात् एवं भवति तानि धर्माणि प्रथमान्यासन्। तो सृष्टेः पूर्वं ये सृग्स्रुवा और प्रोक्षणी प्रणीता स्फ्यः तत्र आज्यस्थाली चरुस्थाली इत्यादि पात्राणां तत्र इदानीं तु उत्पत्तिरेव न पात्राणां तत्र न भवति तत्र प्राप्तिः तदनन्तरम् आज्यमपि न भवति भविष्यमपि न भवति। तो तत्र संवत्सररूपे चिदग्नौ वसन्तमाज्यं ग्रीष्म इत्मः शरद्धविः एवं शरद ग्रीष्म इत्यादि काल अवयवेषु एव हविष्यबुद्धिं निधाय तं स्वाग्नौ जुह्यात् अस्यैव तानि धर्माणि प्रथमान्यासन् अर्थात् ज्ञानात्मकं प्रपञ्चस्य स्वस्मिन् प्रविलापनम् एव प्रथमं यज्ञः ज्ञानात्मकः यज्ञः आसीत्। य इमा विश्वा भूतानि जुह्वत ऋक्संहितायाम् अष्टमे मंडले य इमा विश्वानि भुवनानि जुह्वत क्व जुह्वत स्वस्मिन् इति ब्रह्मणो निजप्रकाशबह्नौ निखिल भुवन हव्य हौतृत्वम् अवगम्यते। तो ब्रह्मणि यद् गीतासु प्रोक्तं ब्रह्म किमर्थं ब्रह्माग्नौ ब्रह्महविर् ब्रह्मार्पणं ब्रह्महविः किं वर्तते शिवमणि जी ब्रह्मार्पणं ब्रह्मविर्ब्रह्माग्नौ ब्रह्मणाहुतं महि ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधि समाधिना।
ये ब्रह्मकर्म समाधिना ब्रह्म एव गन्तव्यं। तत्र सर्वत्र यज्ञ अवयवेषु ब्रह्मबुद्धिः क्रियते, अर्थात ब्रह्म एव भवति। तत्र अर्पणं सृक्सृवा इत्यादीनाम् अर्प्यते, अनेन हूयते इति जुहु इत्यादीनाम् अपि अर्पणम् इति नाम भवति। तो ब्रह्मार्पणं ब्रह्महविः ब्रह्म एव भविः ब्रह्माग्नौ ब्रह्मणा एव हूयते। तत्र निखिल भुवन हव्य हौत्रित्वम् अवगम्यते। हव्यत्वं भुवनानां सप्तदश नव तत्र चतुर्दश भुवनानाम् अथवा सप्तभुवनानां हव्यरूपेण और हौतृत्वम् अपि ब्रह्मण एव। भुवनात्मकः ब्रह्म भुवनातीतं स्वस्मिन् भुवनादिप्रपञ्चं प्रपञ्चं जुह्वति। न च एवमस्ति जीवस्य सामर्थ्यं हव्यकोटिनिविष्टस्य। जीवः स्वयं हव्यकोटौ निविष्टः। कथं जीवः तत्र अल्पज्ञः परिच्छिन्नः, तत् कश्चित् जीवस्य जीवविशिष्टस्य वा अपि तद् भवितुं न शक्यते। अत एव ब्रह्मण एव जगज्जन्मादि हेतुत्वम् और अस्मिन् अत्र यत् प्रोक्तं यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनम्, इहापि ब्रह्मण एव प्रसंगः, न तु कस्यचित् अल्पज्ञस्य जीवस्य। न चैव खे स्वेतरम् अखिलं चराचरं चिदचित् प्रपञ्चम् स्वात्मनि संहृत्य यदा वर्तते परमेश्वरः, तदा सर्वमिदं निरस्तचन्द्रसूर्यादिप्रकाशतया विध्वस्तरात्रिदिवानिशादि दिनादिकालविभागम् अपगतनामरूपविशेषतया स्थूल सूक्ष्म देवमनुष्यादि व्यवहार शून्यं तमो मात्रं वर्तते। अत्र तमः ये वैशेषिकानां तमः पदार्थः भवति किं रामचन्द्रमहाभाग? आचार अभाव स्वरूपमेव स्वीक्रियते, प्रकाशाभावः तमः, भाव रूपता नास्ति। किन्तु पदार्थः पदार्थेषु तु अभावत्वेन तत्र पदार्थता। पदार्थः स एक एव परमेश्वरो निरंकुश प्रकाशः सर्वसाक्षी तदानीं अपि परिशिष्यते। तमोपात्रं व्यवहार शून्यं तेन तु बौद्धानाम् एव अत्र जय जयकारः स्यात्। नहीं, तमो व्यवहार शून्यत्वे प्रपंच शेषित्व परमेश्वरः निरंकुश प्रकाशः सर्वसाक्षी तदानीमपि परिशिष्यते। तथा हि श्रुतिः यदा तमस्तन्न दिवा न रात्रिर्न सन्न चासन् न सन्न चासत् शिव एव केवलः इति। अत्र न सन्न चासत् इति सदसतोः पशुपाशयोः न स्वरूपसत्ता निषिध्यते। अत्र न सन्न चासत् इति सदसतोः पशुपाश सत्ता विपशुपाशः असत्ता विपशुपाशः। तत्र के ये नैयायिकानां मते न भवति, सद्वा भवति असद्वा भवति, सततविलक्षणः विलक्षणं किमपि न भवति। एवमेव एवम् आचार्य। तो न चासत् न सन् न चासत् न सत् न च असत्, तो सदसद विलक्षणत्वम् अत्र यदि सदसद विलक्षणत्वं तर्हि तत्र शून्यत्वम् एव स्यात्। सद्वा स्यात् असद्वा स्यात्, सदसद विलक्षणं किमपि नास्ति। गीतासु तु प्रोक्तम् अनादिमत् परब्रह्म न सदन्नासदुच्यते, किं वर्तते न सन्नासदुच्यते सर्वतः पाणिपादं यत् सर्वतोक्षिशिरोमुखम्। एवं न च असत् इति सदसतोः पशुपाशयोः न स्वरूपसत्ता निषिध्यते। पशुः अपि सद् पशुः असतः पाशः यद्वा सदसतः पशुपाशयोः उभयोः स्वरूपसत्ता न निषिध्यते, किन्तु नामरूप विभागार्हं स्थूलत्वम् एव तावत् भवति। सदसद् विलक्षणं भवति। यत् सर्व स्वप्रकार निरंकुश प्रकाशः सर्वसाक्षी। निरंकुशः मन्ये यत्र निरावरणः केनापि परिच्छेद्यत्व शून्यः स्वप्रकाशः अवशिष्यते। अत्र शंका क्रियते ननु नित्य प्रकाशे शिवे परब्रह्मणि सति अपि कथं तमोमयं जगत् इति चेत्, प्रकाश विमर्श प्रकाश तमः प्रकाशयोरन्योन्य प्रतियोगित्वं वर्तते।
नित्यप्रकाशे शिवे परब्रह्मणि सति अपि तत्र तमोमयं जगत् कथं सम्भवति इति चेत् न स्वयं प्रकाशस्य सर्वसाक्षिणः शिवस्य काः। यदि स्वप्रकाशात्मा शिवः तो तस्मिन् यथा एकस्त्वस्य युक्ति समाधानं भवति अविद्यायां स्थित्वा अविद्या कल्पते। तो तमः आविद्यक तमसः अविद्यावशात् कल्पनया स्वप्रकाशात्मनः स्वसंवेद्याकारतया अवस्थितस्य शिवस्य का हानि। अपरा युक्तिः वर्तते स्वयं प्रकाश सर्वसाक्षिणः शिवस्य तमोमयत्वे सति अपि और तमसः कार्ये सति अपि तस्य तमसः तस्य आवारकत्वं न भवति अनन्तत्वात्। तो आवरकत्वात् तमसः आवरकत्वाभावात् स्वप्रकाशिनः शिवस्य तमसि सति अपि असति वा कापि हानिर्न भवति। नामरूपशून्यतया ग्रहणायोग्येषु विषयेषु विहितकरणशरीरशक्तीनां जीवानां प्रपञ्चग्रहणं नास्ति। मलतिरोहित स्वाज्ञानकारणतया शिवस्य स्वप्रकाशरूपस्यापि पूर्वमिव दर्शनं नास्ति। तस्मात् स्वप्रकाशसु पूर्वमिव दर्शनं नास्ति पुरा न आसीत् इदानीं दृष्टः। साक्षात्कारः अपि शैवागमिकेषु कश्चित् विशिष्टतया परिभाष्यते। यथा तपसः इत्यादि भगवान् शिवः पञ्चवक्त्रः त्रिनेत्रः आविर्भवति मृगेन्द्रागमादौ यथा येषां भरद्वाजादीनां पुरतः शिवः सदाशिवः भगवान् आविर्भूतः इन्द्रस्य पुरतः तादृशः आविर्भावः तत् शैवागमिकेषु साक्षात्कारः न मन्यते। श्रवणमनन जप ऊह समाधि तदनन्तरं भवति साक्षात्कारः। तो साक्षात्कारः मन्ये स्वात्मा भेदेन क्षपितपाशजालस्य और अपाकृतमलवतां यः शिवस्य यादृशं प्रत्यभिज्ञानं भवति तस्य नाम भवति साक्षात्कारः। तो पूर्वमिव अत्र दर्शनं न भवति। तस्मात् निरस्त समस्त कार्य विशेषज्ञानां परम सुषुप्तिमयी महा अवस्था तम इति उच्यते। यदा योगिनां अभाव प्रत्यालम्बनवृत्तिः एवं समस्त कार्य विशेषज्ञानां परम सुषुप्तिमयी महा अवस्था तम अत्र परम सुषुप्ति इति उक्ते अस्मिन् कक्षायां केनचित् ये मातृका चक्र विवेकः अधीतं वा? जी संपदा स्मरण। मातृका चक्र विवेके जीव स्वापः और ईश्वर परमेश्वर स्वापः शिव स्वापः इति द्वेधा ऊह्यते प्रतिपाद्यते। तो जीवस्य व्यष्टिजीवस्य यत् परम सुषुप्तिमयी अवस्था तमः और परमशिवस्य परम सुषुप्तिमयी महा अवस्था। तो प्रलय सुषुप्ति प्रलय वृत्ति साक्षिणी या वृत्तिः सा एव जीवशिवस्य सुषुप्तिसाक्षिणी वृत्तिर्भवति। तत्र व्यष्टिसमष्टिभेदानाम् अपाकरणे अपाकृते सति परम सुषुप्तिमयी या अवस्था सा महा अवस्था तम इति उच्यते। अत्र तम इति पारिभाषिके अर्थे स्वीकार्यं। तत्र तमः वैशेषिकानां तम इति भावपदार्थः अत्र नास्ति। तथा हि स्मृतिः आसीदिदं तमोभूतम् अप्रज्ञातमलक्षणम् इदं तमोभूतम् अप्रज्ञातम् अलक्षणम् आसीत्। तत्र नासदीय सूत्रे यत् अभावः प्रतिपादितं तो असतः अभावः यत् प्रतिपादितं तत्र प्रपञ्चव्यपेक्षया असत् आसीत् इति प्रोक्तं। ब्रह्मदृष्ट्या सदैव सौम्य इदमग्रे आसीत्। तो तत्र केचन असदैव सौम्यमग्रे आसीत् इति प्रतिपादयन्ति। कथं नु सौम असतः सज्जायेत अतो हि सदैव सत्तु एव सौम्य इदमग्रे आसीत्। एवं औपनिषदाः। आगमिकानां मतेपि नाम रूप विभाग अनरः अर्थात नाम रूपयोः मयूराण्डरसन्यायेन यथवा शिम्बीकोशन्यायेन यत्र ऐकलौल्यं भवति विभागानरः सूक्ष्म चिदचित प्रपंच शक्ति सूक्ष्म चिदचित सूक्ष्मावादन पायिनी तत्र उक्तं
हरिवर्तिना अपि अविभादा तु सा अविभादा तु पश्यन्ति सूक्ष्मावादनपायिनी। तो नाम रूप विभागा नरः मध्यमावाचम अपेक्षा सूक्ष्म चिदचिद प्रपंच शक्ति विशिष्टत्वम अनरः सूक्ष्म चिदचिद ते सूक्ष्मावाग अनपायिनी पश्यन्ति वाचम वाचम अपेक्षा प्रोक्तम शिवः केवल इति उच्यते। तो यत् आसीदिदं सृष्टेः पूर्वं यदासीत् तदैव प्रलयानन्तरम् अपि अवशिष्यते। स पुनः सर्गकाले स्वसङ्कल्पमात्रेण समवायिका निरपेक्षमेव स्वस्मात् प्रथम शक्ति परिस्फुरण पूर्वकं पूर्व तत्तद नाम विशिष्टमेव सकलं चिदचिदार्थजातं सृजति प्रकाशयति तथा अभियुक्त सूक्तिः चिदात्मैव हि देवोऽन्तः सदमिच्छावशात् बहिः योगीव निरुपादानम् अर्थजातं प्रकाशये। ये वर्तते कारिकायाम् उत्पलदेव कारिकायाम् प्रथम तत्र समवायी कारण निरपेक्षमेव समवायी कारणं भवति निमित्त उपादान इत्यादि कारणं विना एव। यथा घटादि निर्माणे कुलालः दण्डः चक्रः मृत्तिका इत्यादीनां उपादानत्वं भवति एवं सृष्टिकर्मणि परमेश्वरस्य किमपि न उपेक्षते। तत् कथं भवति तदुच्यते चिदात्मैव हि तेद् योगीव निरुपादानं यथा योगिनः स्वसङ्कल्पेनैव कायव्यूह और येषां प्रकृतेरापुरात् काय तत्र सङ्कल्पेनैव योगिनः कायव्यूहादिवत् सृष्टिं रचयितुं शक्नुवन्ति। तो यथा योगिनः ये दक्षिणामूर्तिसूत्रे भी आगच्छति यथा योगी वयः स्वेच्छया योगीवत्। तो योगिनः स्वसृष्टौ किमपि तेषां दण्डचक्रकुलालमृत्तिका इत्यादीनाम् अपेक्षा न भवति। सङ्कल्पेनैव ते सोकामयत इत्यादिवत् ते यथा योगिनः अर्थजातं प्रकाशयन्ति अर्थं सृजन्ति सङ्कल्पेनैव तथैव सच्चिदात्मा एव देवः अन्तःस्थितम् इव इच्छावशात् बहिः अर्थजातं प्रकाशयति। अन्तः बहिः अग्रे अस्मिन् प्रसङ्गः चिद्गगनचन्द्रिकायाम् आगच्छति। ते अन्तस्थं यथा दर्पणे मुकुरनगरवत् स्वस्मिन् स्वात्मस्वभित्तौ कलयति षट् धरणीमा शिवान्तं जगत्या। स्वस्मिन्नेव चिदचिदार्थजातं ये उपादानं विना एव इच्छावशात् इच्छाशक्तिम् अवलम्ब्य वशीकृत्य अर्थजातं बहिरिव प्रकाशयेत्। इच्छावशात् बहिः अत्र बहिराभ्यन्तरभेदः तत्तु तत् केवलं बिम्ब प्रतिबिम्ब यद्वा तस्य आधाराधेय इति यदि दृष्ट्या भवति। बहिः नाम स्वस्मात् बहिः स्वस्मिन् स्वात्मस्वभित्तौ। ननु मायां तु प्रकृतिं विद्यान् मायिनं तु महेश्वरं तस्माद् विराडजायत इत्यादि श्रुत्या माया पुरुषयोर् उपादानत्वं श्रूयते। कथमेतत् प्रोक्तम् अर्थजातं योगीव निरुपादानम् एव अर्थजातं प्रकाशयति। अस्य अग्रे विवेचनं भविष्यति पत्युरसामञ्जस्यात् इति सूत्रे मायां तु प्रकृतिं विद्यान् मायिनं तु महेश्वरं तत्सर्वं मायया समुत्सर्वम् उत्पन्नं मायायाः एव सर्वं कार्यं वर्तते मायिनः तत् कार्यं नास्ति। तो तस्माद् विराड जायति श्रुत्या मायायाः पुरुषयोः उपादानत्वं श्रूयते। ततो विराड जायत अस्माकं पाठे ततो विराड जायत तस्माद् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिचत। तत्र मायायाः उपादानकारणत्वं श्रूयते। तो भवता निरुपादानम् अर्थजातं योगी इव चिदात्मा एव प्रकाशयति इति कथं प्रतिपादितं। कथं निरुपादानत्वम् इति चेत् सत्यं यथा घटनिष्पत्तौ कुलालस्य स्वशरीर पृथक्त्वेन मृतपिण्डोपादानं दृश्यते तथा न परमेश्वरात् पृथक् सिद्धं मायादि उपादानम्।
इहापि तत्र भङ्ग्या अभिन्ननिमित्तोपादानत्वमेव तावत् समर्थ्यते श्रीकण्ठाचार्येण, किन्तु किञ्चित् सूक्ष्मभेदः अत्र वर्तते। यथा कुलालादिघटादिनिर्माणे कुलालात् पृथङ्मृत्पिण्डादीनाम् उपादानत्वं भवति, एवं परमेश्वरस्य सृष्टेः उपादाने सृष्टिनिष्पत्तौ स्वस्मात् भिन्नं किमपि मृत्तिका इत्यादि निमित्तोपादानम् अभिन्न निमित्तोपादानं न अपेक्षते। अस्य नाम भवति स्फुरत्तावाता। संवितशक्तिरेव स्फुरता स्पन्दमानाः स्वयं स्वात्मानं विश्वाकारेण परिणमते। ध्यायीत ईशानं प्रध्यायितव्यं सर्वमिदं ब्रह्म विष्णुरुद्रेन्द्राः ते संप्रसूयन्ते। सर्वाणि चेन्द्रियाणि सहभूतैः न कारणं कारणानां धाता ध्यानं धाता ध्याता कारणं तु ध्येयः सर्वैश्वर्यसम्पन्नः सर्वेश्वरः शम्भुः आकाशमध्ये। अत्र आकाशमध्ये शम्भुराकाशमध्ये अत्र मुक्तं न तु प्रकृतात् ईशानात् इति शङ्क्यम्। अस्य शङ्का अपि तत्र पूर्वपक्षेण स्वयं प्रस्तुतं। तो तत्र ब्रह्म विष्णु रुद्र ईश्वरः तत्र भूतेन्द्रियग्रहणं दृष्टान्तार्थं जडवर्गसमान योगक्षेमत एव तेपि ब्रह्म विष्णु रुद्रेन्द्राः ते संप्रसूयन्ते। सर्वाणि च इन्द्रियाणि सह भूतैर्न कारणं कारणानां धाता ध्यानं कारणं तु ध्येयः। कारणं कारणानां धाता सह भूतैः तन्न भवति। ध्याता कारणं तु ध्येयः सर्वैश्वर्यसम्पन्नः। ध्याता कारणं ध्येयः सर्वैश्वर्यसम्पन्न। ऐश्वर्यम् अपि अत्र पुनः तत्र अणिमादि ऐश्वर्यसम्पन्नः अथवा सर्वज्ञ नित्यतृप्त्यादि ऐश्वर्यसम्पन्नः सर्वेश्वरः शम्भु आकाशमध्ये अत्र आकाशमध्ये इति श्रूयते। किञ्चित् अग्रे पठ्यताम्। श्रीमन्मुनि जी। ततः सर्वभूतानां यत्र संहारः तत एव सर्वेषाम् उत्पत्तिः इति अनन्तानां तेषां यावत् संगतिः तावत् तत्रैव अनन्तशक्तौ शिवे स्थितिः इति सर्वसंहरता शिव एव ब्रह्मशब्दाभिधेयः। यदुक्तं संहारस्य संसारूपत्वात् तन्मूलक्रोधादि अनर्थगुणसम्बन्धो ब्रह्मणो भवेत् इति तद् अविचारवाग्विलासः। क्रोधादिमूलस्य तमोगुणस्य प्राकृतधर्मत्वात् तत्र परमेश्वर आश्रितस्य तमोगुणस्य एवं अमाङ्गल्यं यदवा क्रोधादि अनर्थगुणसम्बन्धः न भवति। त एव जीवादीनां तत्र उच्यते तन्त्रसिद्धान्ते अपि मायाधस्तनीयेषु प्रकृतिगतस्तनीया मनोबुद्धि अहङ्काराणां सत्त्वरजतमसम्बन्धः भवति। अपशुशक्तयः पशुमातरः अपशुशक्तयः इति प्रतिविज्ञासूत्रे। तो अपशुमातरः तत्र तमसः अर्थात मन इत्यस्य भवति रजोगुणः बुद्धेः सतोगुणम् अहङ्कारस्य तमोगुणं तत्सम्बन्धः गुणानां तमो गुणस्य सम्बन्धः एतेषां सम्बन्धः मायाधस्तनी मायाप्रमात्रिणा सह भवति। जीवस्य बद्धस्य जीवस्य एव तत्सम्बन्धः भवति। और अपशुशक्तयः ये ब्राह्म्यादिमातरः अपशुः अर्थात मुक्तस्य पाशमुक्तस्य अर्थात शिवशक्ति ईश्वर सदाशिव ईश्वरादि दशा शुद्ध विद्या इति दशाम् आपन्नस्य तत् इमा एव शक्तयः भवन्ति। अर्थात मायूर्ध्वानां तम इत्यादि गुणेभ्यः संपर्कः न भवति। इति श्रुतिरेव भवति प्रमाणं परमेश्वरस्य तमसः परत्वे
पौराणिकी फणिधीरपि परमेश्वरे मोहादि निवर्तक अज्ञानादीनां नित्य संबंधम आह ज्ञानम वैराग्यम ऐश्वर्यम तपस्सत्यम क्षमा धृतिः स्पृष्टुत्वा सृष्टृत्वम आत्मसंबोधो यदिष्ठातृत्वमेव च अव्ययानि दशयितानि नित्यं तिष्ठन्ति शंकरे। ये कस्मिन् वर्तते पौराणिके शिवपुराणे वा इताग्रे बहुधा पठ्यते शिवमणि निर्गता वा औ शिवमणि गतः ಈ ನೆಟ್ ಬಾಧ ಬರ್ತದೆ ಸ್ವಾಮಿ ಚರಣ ಛಾತ್ರಾವಾಸ छात्रावासे इतः अग्रे ज्ञानं वैराग्यम् ऐश्वर्यं तपस्सत्यं क्षमा धृतिः सृष्टृत्वमात्मसंबोधो यदिष्ठातृत्वमेव च दश अव्ययानि दशयितानि तिष्ठन्ति शंकरे। अव्ययः येषां नव्येति इति अव्ययः इति कृत्वा एतेषां परमेश्वरस्य अक्षय्यं ज्ञानम् अव्ययं ज्ञानम् ऐश्वर्यं वैराग्यं तपः सत्यं क्षमा धृतिः। शैवपरिभाषायां मोक्षकारिकायां तु सन्ति 62 परिमिताः गुणाः भवन्ति बुद्ध्यादीनां, किन्तु अत्र दशैतानि नित्यं तिष्ठन्ति शंकरे। अत्र ज्ञानम् अज्ञानं वैराग्यम् अवैराग्यं धर्मः अधर्मः वैराग्यम् अवैराग्यम् ऐश्वर्यम् अनैश्वर्यं। तो अत्र केवलं दश एव गण्यन्ते, तथापि नित्यं तिष्ठन्ति शंकरे। अशेष विशेष अशेष विषयामोघ शुद्ध बुद्धि विजृंभणा आत्मशक्ति स्वाद प्रमोद रसिको युवा सदैव युवा भवति सदा षोडशवार्षिका। भगवान दक्षिणामूर्ति सदैव षोडशवार्षिका इत्यादि च संकुचित विश्वव्यूहाः परमेश्वरो हि शिक्षुः सो कामयद बहुश्याम इत्यादि इति बहु प्रपंच भावनायाम् आत्मनो माया लक्षणाम् इच्छायां शक्तिम् आश्रयति सतपो तप्यत इत्यादि सृष्टिक्रियादीनां सर्वेषां तत्र कर्तृत्वं संपादकत्वं वा परमेश्वरस्य ब्रह्मण एव। ब्रह्मा च सांब शिवा एव ब्रह्म इति पुरा प्रतिपादितम्। इतः अग्रे अस्य शिवार्गमणिदीपिका श्वः विचारयिष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मा। ये माययांतरमपि स्थितं जगत् वर्तमानमवभाति बाह्यवत् भूतभावियुगलं यथा पुरं विद्ययाम्ब तव वृत्तिरूपया। पठ्यतां बालक। जी स्वामी। माययांतरमपि स्थितं जगत् माययांतरमपि स्थितं जगत् वर्तमानमवभाति बाह्यवत् वर्तमानमभाति बाह्यवत् भूतभावियुगलं यथा पुरं भूतभावियुगलं यथा पुरं ययाम्ब तव वृत्तिरूपया। विद्ययाम्ब तव वृत्तिरूपया। अस्य पदसंगतिः मीमांसितम् अस्माभिः। हे अम्ब तव वृत्तिरूपया विद्यया मायया अंतरम अपि स्थितं जगत् वर्तमानं बाह्यवत् अवभात्। कथम् अवभाति? मुगुरनगरवत्। दर्पणे प्रतिबिंबिता नगरी यथा दर्पणस्य अभ्यन्तरे प्रतिभाति एवं मायया अंतरम अपि। तो जगत् मायया अंतर्गतम अपि मायांतरवर्ती जगत् स्थितं जगत् वर्तमानम् अवभाति। वर्तमानम् इदानीं सम्प्रति बाह्यवत् अवभाति। यद्यपि बहिर्वर्तते अन्तः वर्तते दर्पणस्य अभ्यन्तरे स्थितं, तथापि वर्तमाने इदानीं स बाह्यवत् अवभाति। भूतभावि युगलं यथा पुरम्। यथा वर्तमानम् अवभाति भूतम् अवभाति भावी अर्थात भविष्यत् व्यवभाति त्रैकालिकं यथा पुरं तव वृत्तिरूपया विद्यया त्रैकालिकेषु
भूते वर्तमाने और भविष्यत् काले अवभाति। पुरुष एवेदं सर्वं यद्भूतं यच्च किं वर्तते भाव्यम उदामृतत्वशेषानो यदन्नेना तिरो तिरोहति। भूतं भवद् भविष्यदिति सर्वं ओंकारमेव यच्चान्यत्र कालातीतं तदप्योंकार एव। तो एवं त्रिकालावच्छिन्नं तद्भवति भगवत्या वृत्तिरूपया विद्यया एवं प्रतिभाति। यद्वा विद्यायां तव वृत्तिरूपया, तो वृत्ति ही और विद्या भगवत्या एव रूपम, अतएव भगवत्या एव एवं त्रिकालेषु व्याप्त्या और स्वस्मिन् स्थितम् अपि जगन् मायया बहिरिव आभाति। हे अम्ब कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्योपरतो शक्ति नारायणी नमोस्तुते। चंड्यां वर्तते क्रमार्थावभासनैकव्रते क्रमरूपिणी कलाकाष्ठादिरूपेण परिणाम प्रदायिनी। कला किं भवति हो? निमेषात् न्यूना भवति कला, विकला, अंशकला ज्योतिषशास्त्रे भवता दीयते। निमेषा अधिका भवति स्वामिचरण। कलातः अधिकं भवति निमेषः। निमेषः न्यूनः, कला अधिका भवति। अधिका भवति। कलाकाष्ठादिरूपेण एक अक्षिस्पन्दः किं भवति? निमेषः, तस्य अष्टमो भागः। कलाया अष्टमो भागः निमेषः। कलाकाष्ठादिरूपेण अत्र काष्ठा मन्ये पराकाष्ठा भवति। सा काष्ठा सा परागति। काष्ठ आदि इति विच्छेदस्य अत्र संगतिः भवति। पदव्यक्तेन काष्ठकला इत्यप्यस्य काष्ठकला इत्यादि रूपेण परिणाम प्रदायिनी विश्वस्योपरतौ शक्ति नारायणी नमोस्तुते। कला रूपेण विश्वस्य परिणाम हेतु भूता और विश्वस्य उपरतिभूता। विश्वं यत्र पर्यवसीयते सदाशिवे स्वकलान्ते लीयते सचराचरं, तत्र विश्वस्य अवसानभूता अपि भवति एव अम्बा एव। तो अतएव क्रमरूपिणी अंतस्थितं जगद आन्तरमपि तव मायया भूतभाविकलं यथा पुरं वृत्तिरूपया विद्यया बाह्यवत् वर्धमानम् अवभाति। वस्तुगत्या सर्वत्रापि अद्वैत प्रस्थाने पूर्णा सत्ता नित्य सिद्धा, आदौ सृष्टेरादौ सिद्धा नित्या इत्यादि सिद्ध्या आंतरी एव स्वीक्रियते। सृष्टि संहारो यत् उत्पद्येते तत्रैव विलीयते च एतद् अद्वैत तत्त्वम् इति प्रथितं विपश्चित पश्चिमेषु। द्वैतं भवति अहन्ते दन्तयोः पार्थक्यं भवति द्वैत प्रथा। द्वैत प्रथायाः सति एव किं भवति? सृष्टिसंहारः, सृष्टिसंहार उत्पत्ति लय तिरोधान। यदि पुनःहन्ता रूपेण सुप्रकाशवात्मना अवस्थितिर्भवति अद्वैत अद्वैत भावः। तो शब्दान्तरेण सृष्टिसंहारा यत्र स्वरूपत्वेन स्थिता आम्नायन्ते तदैव अद्वैतत्वम् इति अद्वैततत्त्वम् इति प्रसिद्धं। तत्र तत्र यत्र स्वरूपत्वेन स्थिता आम्नायन्ते, स्वरूपत्वेन स्थिता आम्नायन्ते नाम यदानीं सृष्टिसंहारादौ यदानीं प्रवृत्तिर्भवति और यत्र अवसीयते। कलाकाष्ठादि उदाहरणं मार्कण्डेय पुराणस्य दत्तं। कलाकाष्ठादिरूपेण परिणामप्रदायिनी कलाकाष्ठ काल अवयवरूपेण। कालावयवः भवति त्रुटिम् आरभ्य प्रलयपर्यन्ता। यदा अस्माभिः गणेशः स्तूयते अनाद्यन्तोपराधीन स्वाधीन भवनत्रयः जयति विरतो व्याप्त विश्वः कालो विनायक। तो काल अवयव रूपेण मात्राम् आरभ्य त्रुटिम् आरभ्य और प्रलय पर्यन्तं प्रलयन्तानाम् अवयव रूपेण कालस्य स्थितिर्भवति। तद्भवति क्रमः। तदनन्तरं भवति स्वरूपेण स्थितिः। अर्थात् काल त्रैकालिक बाध्यत्वाभावः भवति अद्वैतम्। स्वरूपत्वेन संस्थिता विबोध पंचदशिकायां विज्ञानाद्वयवादीपि विज्ञप्तिमात्रमेवेदं सदसदार्थावभासनात् यदवत् तैमेरिकस्या सत् केशचन्द्रादिदर्शनम्
ये विज्ञानाद्वयबाधः ये बौद्धानां वर्तते, बौद्धानां भवति विज्ञानाद्वयबाधः। एवम् आचार्य धर्मोपचारो हि विविधो यः प्रवर्तते विज्ञान परिणामेषु इति विज्ञप्ति मात्रता सिद्धौ उक्तमस्ति। विज्ञप्ति मात्रमेवेदम् असदर्थावभासते तैमिरिकस्य तैमिरिक नेत्र दोषवतां यथा केशचन्द्रादि भवन्ति। ये किं भवति तस्य उरण्डादि ये अस्मिन् अस्माभिः आद्यन्तविभाग मध्यान्तविभागयोगे पठितं। मध्यान्तविभागयोगः अस्य वर्तते वसुगुप्तस्य नहीं मध्यन्तविभागयोगः वसुगुप्तस्य दिङ्नागस्य वसुगुप्तस्य कृतिः। तत्रापि तैमिरिकस्य असत् केशचन्द्रादिषु असत्सु असद्भूतेषु असत्सु केशचन्द्रादिषु चन्द्रादीनाम् अपि दर्शनं भवति तैमिरिकदोषवताम्। एवं विज्ञप्तिमात्रमेवेदम् असद अर्थ अवभासनात् सर्वम् इदं विज्ञप्तिमात्रम्। तो विज्ञप्तिमात्रम् अर्थात् अत्र येषां मते विज्ञप्तिमात्रं किञ्चित् भेदः वर्तते। विज्ञप्तिमात्रे येषां मते यद् विज्ञप्तिमात्रम् अस्मदादीनां तत्र गौडपादकारिकायाम् अपि तत्र वर्तते, किन्तु तत्र भेदः तत् निरधिष्ठानभ्रमः निरधिष्ठान असदर्थावभासनं भवति तेषां सदधिष्ठानत्वेन एवम् अवभासः अस्मदादीनां पक्षः। इत्यनेन बाह्यत्वनिषेधमुखेन आन्तरत्वं स्फुटं प्रतिपादितं। ब्रह्माद्वैतवादेपि ब्रह्मैव एक परमार्थतत्त्वं दिव्यरूपं दृश्यं तु सर्वं तद्विकारजातम् आविद्यकं तत्रैव तादात्म्येन अध्यस्तम् अविद्यापरिणामरूपं सृष्टिदृष्टिवादावो अङ्गीकृत्यापि क्रमेण प्रातिभासिकव्यावहारिक सत्ताद्वयं स्वीकृत्य सर्वोपप्लवः प्रशमितः। एतेषां मते यथा अस्मदादीनां प्रातिभासिक व्यावहारिकी सत्ता स्वीक्रियते एवं एभ्यः अभूत संप्लवः इति एभ्यः प्रतिपाद्यते। तो अभूत संप्लव इति रीत्या ये यत् तात्कालिकं यत् किमपि विज्ञप्ति मात्रं भवति तत्सर्वं सिद्ध्यति। वादवैमत्येपि प्रपञ्चस्य मिथ्यात्व अर्थात अपारमार्थिकत्वं ब्रह्माद्वयवादस्य अक्षुणत्व संस्थापकम्। केषाञ्चित् मते निषेधमुखेन बौद्धादयः फलितार्थः और सदधिष्ठान प्रतिपादन मुखेन अस्मदादयः चरितार्थः। तो एवं येषां मतेपि बौद्धानां मतम् अपि तत्र प्रपञ्च निषेधं यावत्तु समीचीनं, किन्तु तत्रेभ्यः आदौ एव अधिष्ठानत्वम् और अधिष्ठान तत्र अधिष्ठानकारः क्रियते, प्रमाणानादरः क्रियते। अतैव येषां युक्त्या अपि यद्यपि अस्माकं स्फुरत्तावादः सिद्ध्यति तथापि तन्न करणीयं न आसादनीयम् इति कः खण्डनखण्डखाद्यतारः। यद्यपि स्वप्रकाशत्वं सिद्ध्यति तो तथापि बौद्धानां युक्त्या यद्यपि प्रपञ्चनिषेधः भवति अस्मदादीन् अपेक्ष्य अपि निपुणतरः प्रपञ्चनिषेधः प्रपञ्चस्य असत्तायेभ्यः प्रतिपाद्यते तथापि निरधिष्ठानत्वस्वीकारात् और प्रपञ्चस्य तत्र निरधिष्ठानत्वस्वीकारस्य प्रमाणानादरात् च येषां मतं नादर्तव्यम्। अजातवादस्य पारमार्थिकत्वम् उद्घोषयता गौडपादेन माण्डूक्योपनिषत्कारिकासु भूततो वापि सृज्यमाने समाश्रुतिः निश्चितं युक्तियुक्तं च यत्तत् भवति नेतरत् नेहनानेति चाम्नायात् इन्द्रो मायाभिरित्यपि इन्द्रो मायाभिः पुरुरूप ईयते इत्यस्य उल्लेखः क्रियते भगवता गौडपादाचार्य। अजायमानो बहुधा मायया जायते तु स यन्तः अजायमानो बहुधा विजायते तु अजायमानः तर्हि बहुधा जनो कथं भवति मायया एव भवति। माया नाम अत्र भगवतः लीलाशक्ति। एतत्तत् सज्जना अवनखलनिग्रहाय भगवतः यत् अवतारादीनाम् अवतारः भवति
तस्य नाम बहुधा जायत्व बहुधा जन्मत्व। तो तद बहुधा जन्मत्वम अजायमानः सन्नपि बहुधा जायते तेन अजायमानः वा स्यात् बहुधा जायते इति वा स्यात्। तो यदि अजायमानः तर्हि पारमार्थिक परमार्थतः जायमानः तो तस्य यत् बहुधा विजायते अभिजायते इति तु मायिकं भवितव्यम्। इंद्रो मायाभिः पुरुरूपय्यते अस्य इन्द्रः एकैव इन्द्रः नानास्थलेषु आहूयमानः इन्द्राय वौषट् इति जनेभ्यः आहुतयः दीयन्ते। स तु इन्द्रः तावत् प्रतिमखं भिन्नं भिन्नं रूपमासाद्य तत्र उपतिष्ठति। तस्य अर्थः केनचित् विदुषा एवं प्रतिपादितम् इन्द्रो मायाभिः पुरुरूपय्यते। तद्वदेव एक एव अजायमानः अर्थात् परब्रह्म मायया बहुधा विजायते। सम्भूतेरपवादाच्च संभव प्रतिषिध्यते कोन्वेनं जनयेदिति कारणं प्रतिषिध्यते। तो तत्र कार्यकारणभावः अत्र न सुसङ्गतं। सम्भूतेः अपवादाच्च एकः सम्भूतिः अपरः अपवादः। तो एवं सति संभवः प्रतिषिध्यते। अन्यदाहुरसम्भवा ये ईशापनिषदि किं वर्तते अन्यदेवाहुरसम्भवात् इति शुश्रुमधीराणामीनस्तत्याचक्षिरे सम्भूतं च विनाशं च यस्तद्वेदो भयं सः सम्भूत्या मृत्युं तीर्त्वा असम्भूत्या मृत्युं तीर्त्वा सम्भूत्या मृतमश्नुते। तो सम्भूतेः अपवादः तो संभवः अत्र प्रतिषिध्यते कोन्वेनं जनयेदिति कारणं प्रतिषिध्यते। ये अत्र अजातवादे तु तदेतदुत्तमं सत्यं यत्र किञ्चित् न अतीव निर्विण्णानां कृते ये प्रपञ्चे अत्यन्त तुच्छ बुद्धिमांसः सन्ति प्रपञ्चस्य कस्मिंश्चित् अपि देशे येषां महत्त्वबुद्धिः न वर्तते तेषां कृते ये मुख्य एकजीववादः अजातवादः दृष्टिसृष्टिवादः वर्तते। प्रपञ्चस्य आविद्यकत्वेन ब्रह्मणो दृग्रूपतया चान्तरत्वमेव समर्थितं भवति। अद्वैतवादेषु त्रिषु अपि मायायाः सद्भावोऽपि निखिलव्यावहारिककार्योपपादनाय स्वीकृत एव। केवलं जगज्जन्मादिहेतु इत्यस्य जगज्जन्मादिहेतुत्व साधनाय एव मायिकत्वं स्वीक्रियते। अन्यथा तु कैश्चित् व्यावहारिकी वा प्रातिभासिकी वा सत्तापि न स्वीक्रियते। माया ही अघटिता घटमाना घटिष्यमाणा घटना घटन प्रतीयसे। अघटित घटना प्रतीयसी नाम अघटित घटना घटन पटीयसी अघटमाना पटीयसी अघटिष्यमाण घटना पटीयसी। अघटित पुरा पूर्वे सृष्ट्यादौ अघटित घटना पटीयसी वर्तमाने घटमाना घटना पटीयसी और अग्रे भविष्यद्रीत्या घटिष्यमाण घटना पटीयसी भवति। माया शक्ति दुर्घट शक्ति पूर्णसत्तायाः तत्तन्नाम भेदभिन्नायाः प्रसिद्धे प्रस्थानत्रय एव नाद्वैतवाद पक्षः। अपि तु अन्येपि बहवः तत्र प्रस्थानत्रयी अत्र ब्रह्माद्वैतवादः वर्तते। अद्वैतवादेपि बहुविधाः सन्ति। ये कति सन्ति इति रामचन्द्र महाभाग अवच्छेदवादः प्रतिबिम्बवादः आभासवादः सृष्टिदृष्टिवादः दृष्टिसृष्टिवादः अजातवादः एवं षट् संख्याकाः अस्य मतान्तराणि सन्ति अद्वैतवादे। तो एतावता प्रस्थानत्रय्याम् अद्वैतवादपक्षः। अन्येपि बहवो अद्वैतवादाः तत्तत् शास्त्रेषु साङ्गोपाङ्ग सुसज्जिताः प्रभूतप्रामाणिकवचनयुक्ति विद्वदनुभवयुक्ता प्रशस्ताः प्रतिभान्ति। एतावता तु अद्वैतवादं शास्त्रीय महावाक्यार्थम् अनुसृत्य अद्वैतवादः भवति प्रस्थानत्रय्याम्। अन्यत्र अद्वैतवादः भवति अद्वैतवाद वाक्यो निर्विकल्पवाक्यार्थोपस्थितिपूर्वकम् अद्वैतवादः भवति। तत्र तत्त्वं पदयो यदुक्तं तत् दक्षिणामूर्तिस्तोत्रे गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशया तत् कथमेतत् निर्विकल्प वाक्यार्थोपस्थितिवशात्
तत्र तत् त्वम् इत्यादि पदानां लक्षणया व्यञ्जनया औ तत्र किं जहदाजहदलक्षणया बाधसमानादुःकरणेन तन्न भवति। केवलं तत् इति पदार्थानां तत् त्वम् इत्यादि पदार्थानां वाक्यार्थस्य निर्विकल्पवाक्यार्थोपस्थितिः तत्र भवति अङ्गम्। अर्थात् गुरुणा शिष्यात् शाम्भवोपायसदृशम् एव तत् भवति। अकिञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधितः। इहापि उत्तमाधिकारी शिष्यविषये सकृतशास्त्रीयेणैव महावाक्येन समूलस्य तस्य ज्ञानस्य निवृत्तेः इति कृत्वा युपाहवनीयादिवत् तत्र शास्त्रप्रामाण्यं पुरस्कृत्य शब्दप्रमाणं पुरस्कृत्य पदद्वयोः ऐक्यं स्थाप्यते। गुरुणा उच्यते शिष्यस्तु छिन्न संशयः गुरोर्वक्त्रात् आगतम् इति कृत्वा शिष्यः उभयोः ऐक्यं विधाय तत्र उभयोः भेदापादक हेतून् निरस्य उभयोः ऐक्यम् अनुसन्दर्भापि स्वात्माभेदेन अभ्युपगच्छति। तो अन्येपि बहवो अद्वैतवादः तत्तद् शास्त्रेषु साङ्गोपाङ्ग सुसज्जिताः। तत्तेषु अन्यतमः अद्वैत प्रस्थान अद्वैत संप्रदाय व्यतिरिक्ता शैवागमिकेषु अहमर्थः यद्भवति अहमर्थपर्यशिवस्य अहमर्थ अकारम् आरभ्य मकारपर्यन्तं यो अहमर्थः सो तदैव स एव अहमर्थः तम् अहमर्थम् अभिज्ञाय तस्य अहमर्थस्य तु आभिमुख्येनैव अभिज्ञानं भवितुमर्हति। तम् अहमर्थं प्रत्यभिज्ञाय तेऽपि अद्वैतवादे स्थिताः ते भवन्ति ईश्वराद्वैतवादिनः साङ्गोपाङ्गसुसज्जिताः भूतप्रामाणिकवचनयुक्तिवित्तदनुभवयुक्ताः प्रशस्ताः प्रतिभान्ति। शाक्ताद्वैतोऽपि अत्र प्रस्थानत्रय्याः भाष्यात् पूर्वम् अद्वैतवादम् आसीत् इत्यपि न विस्मर्तव्यम्। श्रीमद्भागवते किं वर्तते बॉबी वडजी रामचन्द्रमहाभागा न बृहदारण्यके स आत्मानमेवावीत सो बिभ्यत कस्मान् विभेमि द्वितीयात् वै भयं भवति। तो सृष्टेः पूर्वमेव अद्वैतवादम् आसीत् सद्वितीयत्वाभावात्। तो तत् भयः किं कृतं तत्र आत्मैव आसीत् तर्हि भयस्य उपस्थितिः कथं जाता? अज्ञाने अज्ञानं तत्र अस्तित्वमेव नास्ति अज्ञानम् आसीत् अज्ञानसम्पर्केणैव स तु स ब्रह्मा अज्ञानसम्पर्कं नाम पराभिज्ञताभावः तदज्ञानं स्वयम् आत्मानं न जानाति स्म अहं कुतः आगतः तर्हि एव तम् आत्मानम् अविज्ञाय स तु सोऽविभ्यत कस्मान् विभेमि इति आत्वै भयं भवति। तत्र अहम् एक एव अस्मि और तर्हि विवेकवृत्त्यविच्छिन्ना वृत्तिः तदानीं स्वतुपूर्णा नो चेत् स तु भीतत्रस्त एव पौराणिकेषु इव स भीतः त्रस्तः कमलनाले प्रविष्टः कल्पकल्पान्तपर्यं तस्मिन्नेव दन्द्रम्यमाणः स व्यामुग्धः स्थितः हिरण्यगर्भः। किन्तु प्रथमः भीतिः कस्मान् विभेमि इति तत्र भयहेतुः आसीत् अज्ञानम्। यदानीम् आत्मानमेवावीत अहमस्मीति अहमर्थः तस्य अहमार्थं ज्ञातवान् तदानीं स सम्पूर्णं जगज्जन्म तस्य जगत् अहमर्थ पर्यवस्य एव वेदः इत्यपि रहस्यागमे प्रसिद्धम्। तो यदानीम् आत्मानं स आत्मानमेवावीत स्वसंविदाकारः स्वप्रकाशात्मानं स्वात्मानं ज्ञातवान् तदानीं तस्य भयं निवृत्तम् और तदनन्तरं तस्य सृष्ट्यादि योग्यता च समुत्पन्ना। एवं तत्र ये महात्मना महतां वचोभिः अस्माभिः ज्ञातम्। शाक्ताद्वैतोऽपि स्वीययुक्त्यनुभवाभ्याम् अप्रतिम एव। अत्रापि शक्तिरेव एकं मौलिकं तत्त्वं शुद्धसंवितरूपम्। चिदानन्दघनम् अलौकिकदिव्यशक्तिसमुपोद्वलितं साधनामार्गनिष्णातेरैव भावनादार्ढ्येन परिशीलयितुं क्षमः। अत्र केवल यथा ये भगवत्याः हस्ते किं भवति असि नाम तत्र प्रतीकोपास्तौ असिः भवति खड्गम्। तो अकृत अपरप्रमायाः छेदने या असिः समुच्यता सा एव असिः पदद्वयोः ऐक्यविधायिनी वर्तते।
असिपदावच्छिन्नं चैतन्यं पदद्वयोः लक्षार्थं वाच्यार्थं न लक्षार्थं लक्षार्थदिशापदद्वयोः ऐक्यविधायिनी ईश्वर इच्छा वर्तते। स्वातन्त्र्यशक्तिरेत एव एतस्या महाबलं तत्कृते किमपि असाध्यमशक्तिं दुर्वादं नास्ति। वाङ्मनसयोर अगोचरम् अपि अत्र साक्षात् क्रियते। शक्तेः शिवस्य वा अन्तरत्वव्यापकं वचनं भूरिशः प्रयुक्तं तन्त्रागमेषु एतद् भिन्नदर्शनेषु तन्वतं हृदयेनानुमतम् अपि कण्ठीरवेण लिखितं प्रतिपादितं च नास्ति। एतद् भिन्नदर्शनेषु अपि क्वचित् वर्तते, किन्तु तत् प्रायशः तत्र सम्प्रदायः तेषाम् अविच्छिन्नपरम्परातः सम्प्रदायः न प्राप्यते। सृष्टेः प्राक् प्रलयावस्थायाश्च चर्चा यथान्यशास्त्रेषु प्रभूतं मन्यते तथा अत्र शैवशाक्तदर्शनेषु न कृतं क्रियमाणं वा दृश्यते। केवलं कामकलाविलासप्रथमपद्ये अन्तरलीनविमर्शः पातुमहेश प्रकाशमात्रधनुः इत्यत्र महेशस्यन्तर्विमर्शप्रलीनताया अवस्थितो वर्णितः। परमे महेशस्य अन्तः विमर्शः प्रलीनतया अवस्थितः वर्णितः। तुल्यवित्ति वेद्य नास्ति शक्तिरन्तः प्रविलीन प्रकाशः शिवो वर्णनीयतया अवशिष्यते। एतेन शिवशक्त्योः नामभेदे अपि अभिन्नद्वयोर् अन्योन्यस्मिन्नन्योन्यस्य अन्तरलीनत्वम् अर्थात् आपद्यते। सृष्टिः प्राक् शिवः शक्त्याश्रयत्वेन शक्तिश्च शिवाश्रयत्वेन तिष्ठति। प्रकल्पने अवबोधसौकर्याय न कोऽपि दोषः। अत्र वस्तुतस्तु शिवयोः अविनाभाव एव अद्वैतम् इति आमनन्ति इमे शैवागमिकाः। अनयोः पार्थक्यम् एव तावद् भवति द्वैतम्। प्रेक्षावत् उत्प्रेक्षाया अवधेयो विषयः शक्तिगर्भे लीनं जगद इच्छामात्रेण बहिरात्मना भासत इति चिद्रूप शिवशक्त्योर्विभवविलास एव स्वातन्त्र्याविधानः। अवलोकनं प्रथनं वेदनं विद्या शुद्धा चासो विद्या इति शुद्धविद्या। विद्यानाम् अवलोकनं प्रथनं वेदनं भवति विद्या शुद्धा चासो विद्या शुद्धविद्या। तत्त्वक्रमे शुद्धविद्या पंचमं तत्त्वं शिवादिशुद्धविद्यान्तं तत्त्वं शुद्धाध्वपदेन व्याह्रियते। तो शुद्धाद् शुद्धाध्व मिश्राध्व अशुद्धाध्व इति त्रिसृषु सकला विज्ञानाकला प्रलयाकला मंत्रा मंत्रमहेश्वरा शक्तिः शिवश्च तत्र एतेषां शुद्धत्वपदे विद्या नाम भवति अत्र तव विद्या वृत्ति उत मूले यत् वर्तते विद्यायां तव वृत्तिरूपया। अत्र विद्यायां तव वृत्तिरूपया विद्यया हे अम्ब एतत् सर्वं वर्तमानम् अवभाति। मायया अन्तरमपि जगत् बहिः तु जगत् तत्र किं भविष्यति जगत् भविष्यति मायाधस्तनीयं तत्त्वं मायामारभ्य धरण्यन्तं यत्किमपि विश्वजातं तत्सर्वं यद्यपि बहिर्भूतं तथापि अन्तरवत् प्रतिभाति। तद्विप्रकारः भवति तव वृत्तिरूपया मायया। विद्या शुद्धविद्यादशायां अंतःस्पंद बहिस्पंद द्विधा भवति। एक तो परिस्पंदः भवति अंतर्निमेषः अंतः परिस्पंदेन तत्र विद्यायाः इदन्ता चैत्य अंशः चिति प्रविलापनतारतम्येन शुद्धार्थेषु उपरि गतिर्भवति। उपरितनेषु और प्रवृद्धे चैत्यांशे चैत्येन आच्छन्ना चिदा भवति मायाधस्तनीयेषु बहिर्भूता गति। तो तव वृत्तया यदि केवलं शुद्ध विद्या मात्रं तत्र आश्रियते तो विद्यापुच्छं माया इति कृत्वा मायायाः मायाधस्तनीयः शून्य प्रमातुः सर्वं बहिरिव अवलोक्य कंचुकपञ्चकेन निबद्धः जीवशिवः माया प्रमाता यद्वा अवरप्रमाता तस्य अधस्तनीयं प्रपञ्चम् आत्मनः पृथग्भूतं जानाति। अन्तः तव वृत्तयाम्बिके
अंब हे अंब तव वृत्त्या विद्यया तव वृत्तिरूपया तव वृत्तिरूपया वृत्त्या विद्यायां शुद्धविद्यादशायाम् अन्तःपरिस्पन्दः भवति अन्तःपरिस्पन्देन सम्पूर्णं चैत्यं चिदिप्रविलाप्य स तु विद्या उपरितना शुद्धार्थेषु किं नाम ईश्वर सदाशिव शक्ति शिव दशाम आपद्यते और शिव दशायां स्वप्रकाशात्मना स्वसंविदाकारतया अवतिष्ठति शक्ति दशायां स्वसंविदाकारतया अवतिष्ठते और शिव दशायां स्वप्रकाशात्मना अवतिष्ठते इत्यस्य निगूढोऽभिप्रायः अस्य व्याख्यां श्वः पुनः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय। आय सततं पंचकृष्य विधायिने इदानंद स्वात्म परमार्थ नारायण। प्रणमिन्ते स्वामी। सच्चिदानंद रूपाय परमात्मा